स्कंदमाता का 3 मंत्र अपने जीवन में 11 बार भी सुन लिया तो आपका पुत्र सब दिन निडर होकर घूमेगा। सनातन धर्म शास्त्रों के अनुसार मां दुर्गा के 5वें स्वरूप को स्कंदमाता के नाम से जाना जाता है। भक्तों जो अपने भक्तों के पुकार को सुनकर रक्षा करने शीघ्र पहुंच जाती है। जो भी भक्त मां दुर्गा के इस रूप को याद करते हुए इन मंत्रों का नित्य एक माला जाप करते हैं या मंत्र उच्चारण पाठ को सच्ची श्रद्धा भाव से श्रवण करते हैं, उन्हें स्कंदमाता संतान सुख के साथ साथ सभी प्रकार के सुखों से लाभान्वित करती हैं। मान्यता है कि स्कंदमाता जिस प्रकार भगवान कार्तिकेय जी को अपने गोद में बैठाकर सुरक्षित रखती है, उसी प्रकार अपने भक्तों के संतानों को सुरक्षित रहने और बल बुद्धि ज्ञान से परिपूर्ण रहने का आशीर्वाद प्रदान करती हैं। शास्त्रों के अनुसार कोई भी भक्त नवरात्रि के 5वें दिन एक माला जाप करके या मंत्र उच्चारण पाठ को पूरा 108 बार श्रवण करते समय अपने निज मनोरथ को पूर्ण करने की विनती स्कंदमाता से करते हैं, उन्हें माता का आशीर्वाद बहुत ही तीव्र गति से प्राप्त होता है। भक्तों, अगर आप खुद की और अपने सभी संतानों की रक्षा एवं सभी मनोकामनाओं की पूर्ति होने की कामना करते हैं तो मंत्र उच्चारण पाठ को सुनते समय सभी मनोरथ पूर्ण करने की विनती स्कंद माता से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। स्कंद माता आपके सभी मनोकामनाओं को पूर्ण करना प्रारंभ कर देंगी, क्योंकि ये बहुत ही प्रभावशाली और अत्यंत लाभकारी मंत्र है। भक्तों, सच्ची श्रद्धा से मंत्र उच्चारण पाठ को पूरा श्रवण करें। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासन गता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कंद माता यशस्विनी। या देवी सर्वभूतेषु मा स्कंद माता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कंद मातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रित करद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमातारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं क्लीं स्कन्दमातायै नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए मां दुर्गा पर भरोसा रखें। स्कंदमाता आपकी सभी मनोकामनाओं की पूर्ति शीघ्र करेंगी भक्तों।